पाठे ऋग्वेदस्य परिचयम् अग्निदेवताकस्य प्रथमसूक्तस्य आदितः मन्त्रत्रयञ्च भवन्तु ज्ञातवन्तः। तत्र प्रथमे मन्त्रे होत्रादिना पुरोहितः यज्ञस्य होता ऋत्विक् रत्नधातमः अग्निर्देवः स्तुतो याचितो वा वर्तते। द्वितीयमन्त्रे पूर्वजैः नूतनैश्च इड्यः अग्निः इह यज्ञे देवान् आवहतु इति प्रार्थना कृता वर्तते। तृतीयमन्त्रे स्तोता अग्निद्वारा प्रतिदिनं वर्धमानं यशोयुक्तम् अतिशयेन पुत्रादिवीर्युक्तञ्च धनम् अवाप्नोति इति प्रतिपादितं विद्यते। तदेतत् सर्वं भवद्भिः स्मृतं स्यादेव। अस्मिन् पाठे तस्यैव नवमन्त्रात्मकस्य अग्निसूक्तस्य अवशिष्टानां षण्णां मन्त्राणां व्याख्यानं प्रस्तूयते। येषामपि मन्त्राणां छन्दः गायत्री, ऋषिः मधुच्छन्दा वैश्वामित्रः, देवता अग्निश्च वर्तते इति बोध्यम्। तत्र चतुर्थः मन्त्रः वर्तते अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसि स इद्देवेषु गच्छति। अर्थात हे अग्ने यम यज्ञं त्वं पालयसि त्वं रक्षसि सः त्वया पालितः रक्षितः हिंसादिरहितः एव यज्ञः देवेषु तेषां तृप्तिं जनयितुं स्वर्गे गच्छति इतः गच्छति इति भावः अस्मिन् मन्त्रे वर्णितः वर्तते। तत्र तावत् अस्य मन्त्रस्य अन्वयं पश्यन्तु भवन्तः। अग्ने यम् अध्वरं यज्ञं विश्वतः परिभूः असि स इत देवेषु गच्छति। अत्र मन्त्रे यानि पदानि सन्ति तेषाम् अर्थान् पश्यन्तु। अग्ने इति संबोधनान्तं पदं वर्तते। अर्थात हे अग्ने, अग्निनामक देव। अध्वरम, अध्वरम अर्थात हिंसारहितम। यतोहि अग्निना पालितं रक्षितं वा यज्ञं राक्षसादयो हिंसितुं नैव प्रभवन्ति। अतः अग्निपालितं यज्ञं हिंसारहितं यम यज्ञम अर्थात तद्यजनं विश्वतः सर्वासु दिक्षु परिभूः अर्थात परितः प्राप्तवान् असि अर्थात वर्तसे सः सः अर्थात त्वया अग्निना विश्वतः प्राप्तः आवृतः रक्षितः यज्ञः इत अर्थात एव देवेषु अर्थात तत्तत् देवतासु तृप्तिं जनयितुं संतोषम् आविर्भावयितुं स्वर्गे गच्छति याति उपतिष्ठते वा। अर्थात इत शब्दस्य अर्थः एव इति, अन्यत् सर्वं स्पष्टं वर्तते। अस्य मन्त्रस्य अर्थः एवं भवति होता यजमानादिर्वा अग्निं सम्बोधयन् अग्निम् अभिमुखीकृत्य वदति निवेदयति प्रार्थयते वा यद् हे अग्ने अर्थात हे अग्निनामक देव त्वं यम यज्ञं सर्वासु दिक्षु सर्वतः प्राप्तवान् असि स एव यज्ञः अर्थात त्वया सर्वतः पालितः संरक्षितः एव यज्ञः तृप्तिं जनयितुं संतोषं भावयितुं प्रकटयितुं देवेषु गच्छति। अर्थात स एव यज्ञः सुसंपन्नः सन् देवानां पुरतः तृप्तिजनकतया संतोषजनकतया वा समुपस्थितो भवति। अस्मिन् मन्त्रे अध्वरः इति पदम् आगतम्। अध्वरम् इति द्वितीयैकवचनान्तं रूपं, तस्य प्रथमैकवचनान्ते अध्वरः इति रूपं भवति, भवन्तः जानन्ति एव। अस्य शब्दस्य कः अर्थः चेदुच्यते ध्वर्यन्ते
अर्थात बध्यन्ते अस्मिन् इति ध्वरः। ध्वी धातुः वर्तते हिंसायां। न ध्वरः अध्वरः अर्थात हिंसारहितः यज्ञः। अध्वर इति यज्ञ नाम ध्वरतिर्हिंसा कर्मा तत्प्रतिषेधः इति निरुक्तेऽपि प्रोक्तम्। तदनुसारं हिंसारहितः यज्ञः अध्वरः भवति इति बोध्यम्। अस्य अग्निसूक्तस्य चतुर्थो मन्त्रो वर्तते अग्ने यं यज्ञमध्वरं विश्वतः परिभूरसि स इद्देवेषु गच्छति। अर्थात हे अग्ने त्वया यह यज्ञः संरक्षितः पालितो वा वर्तते स एव यज्ञः स्वर्गादिलोकेषु देवानां तृप्तिं जनयितुं गच्छति इति भावः अस्मिन् मन्त्रे प्रकाशितो वर्तते। अस्य मन्त्रस्य अन्वयं पश्यन्तु भवन्तः। अग्ने यम् अध्वरं यज्ञं विश्वतः परिभूः असि स इत देवेषु गच्छति। अस्मिन् मन्त्रे यान्यपि पदानि सन्ति तेषां समेषामपि पदानाम् अर्थान् पश्यन्तु भवन्तः। अग्ने इति संबोधनान्तं रूपम् अस्ति, अर्थात हे अग्ने, अग्निनामक देव। अध्वरम् अर्थात हिंसारहितं। जानन्तु भवन्तः यत् अग्निना पालितं संरक्षितं वा यज्ञं राक्षसादयो हिंसितुं नैव प्रभवन्ति, नैव तं यज्ञं विनाशयितुं क्षमन्ते। अतः अग्निना पालितः यज्ञः हिंसारहितः अध्वरः भवति इति तात्पर्यम्। अस्तु, अध्वरम् अर्थात हिंसारहितं। यं यज्ञम् अर्थात यद यजनम्। विश्वतः अर्थात सर्वासु दिक्षु। परिभूः अर्थात परितः प्राप्तवान्। असि अर्थात वर्तसे। सः अर्थात त्वया अग्निना विश्वतः प्राप्तः संरक्षितः पालितो वा यज्ञः इत अर्थात एव। इत शब्दस्य अर्थः एव। देवेषु अर्थात तत्तद्देवतासु तृप्तिं जनयितुं संतोषं जनयितुं स्वर्गे गच्छति अर्थात याति उपतिष्ठति वा। अतः परं पंचमो मंत्रः वर्तते अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत्। अस्मिन् मन्त्रे वर्णितम् अस्ति यत् अग्निः अन्यैः देवैः सह अत्र आगच्छतु अर्थात अन्यानपि देवान् आदाय अत्र समायातु इति प्रार्थना अस्मिन् पंचमे मन्त्रे कृता वर्तते। तत्र तावत् अस्य मन्त्रस्य अन्वयं पश्यन्तु भवन्तः। होता कविक्रतुः सत्यः चित्रश्रवस्तमः अग्निः देवः देवेभिः आगमत्। वस्तुतः अत्र प्रायः अधिकानि पदानि विशेषणवाचकानि सन्ति, प्रथमान्तानि स्पष्टमेव तत्सर्वम्। मन्त्रघटकानाम् एतेषां समेषामपि पदानाम् अर्थान् भवन्तः पश्यन्तु। होता अर्थात अस्य शब्दस्य अर्थः भवति होम निष्पादकः, हवनादि संपादकः इति। कविक्रतुः अस्य अर्थः क्रांतप्रज्ञः अर्थात अशेष ज्ञान संपन्नः, क्रांतकर्मा सिद्धकर्मा वा इति। अत्र कवि शब्दः क्रांतवचनो वर्तते, न तु मेधावी वचनः। क्रतुः प्रज्ञानस्य कर्मणो वा नाम अस्ति, अर्थात क्रतुः नाम प्रज्ञानं कर्म वा। सत्यः अर्थात सत्सु साधुः सत्यः, अनृतरहितः। यतोहि इष्टे सति अवश्यं यज्ञे कृते सति अवश्यं फलं प्रयच्छति इति भावः। अतएव सः अग्निः सत्यः इत्युच्यते।
यतो हि तत्र यजनं स्यात् फलप्राप्तिश्च न स्यात् एवं भवितुं नार्हति। स च अग्निः सत्यः अनृतरहितः वर्तते। यत्किमपि फलम् उद्दिश्य अनुष्ठानादिकं विधीयते तत्फलं सः अवश्यं यजमानाय प्रयच्छति, अतः सत्यः इति। अस्तु, चित्रश्रवस्तमः अस्य अर्थः श्रूयते इति श्रवः अर्थात कीर्तिः यशः। अतिशयेन चित्रकीर्तियुक्तः देवः, देव शब्दस्य अर्थः दानादिगुणयुक्तः अर्थात दाता, दीपयिता, द्योतयिता वा। अग्निः, अग्निनामकः देवः। देवेभिः अर्थात अन्यैः हविर्भोजिभिः देवैः सह आगमत् अर्थात आगच्छतु। तदनुसारम् अस्य मन्त्रस्य अर्थः भवति अग्निः देवैः सह अस्मिन् यज्ञे समागच्छतु, समायातु। ननु कीदृशः अग्निः अस्मिन् यज्ञे समागच्छतु तर्हि उच्यते होता अर्थात होम निष्पादकः, होमादि यज्ञ विहित सकल कर्म संपादकः अग्निः अन्यैः देवैः सह अस्मिन् यज्ञे समागच्छतु। अपि च क्रांतप्रज्ञः अर्थात अशेष बुद्धि संपन्नः, क्रांतकर्मा अर्थात सिद्ध कर्मा, सत्यपारायणः, सत्यः इत्यस्य अर्थः सत्यपारायणः, अतिशय कीर्तियुक्तः यः अग्निर्देवः। स च अग्निदेवः अन्यैः देवैः सह अस्मिन् यज्ञे समागच्छतु। अस्मिन् मन्त्रेऽपि देवेभिः इति पदम् आगतम् अस्ति। इदं तृतीया बहुवचनान्तं रूपम्। लोके देवशब्दस्य तृतीया बहुवचने देवैः इति रूपं भवति। यतो हि देवशब्दात् तृतीया बहुवचने भिस् नामके प्रत्यये कृते देवभिस् इत्यवस्थायाम् एकं सूत्रम् अस्ति, अतो भिस ऐस्। तदनुसारं भिसः स्थाने ऐस् इत्यादेशः जायते, अतः देवैः इति रूपं सम्पद्यते। किन्तु वेदे अयम् ऐसादेशः बहुलं छन्दसि इति सूत्रेण विकल्प्यते। अर्थात वेदे क्वचित् ऐसादेशः भवति, क्वचित् ऐसादेशो न भवति, अतः ऐसादेशपक्षे देवैः इति रूपं भवति, ऐसादेशभावपक्षे देवेभिः इति रूपं भवति। यथा भद्रं कर्णेभिः तथैव अत्रापि देवेभिः। अर्थात वेदे देवैः देवेभिः एतत् रूपद्वयमपि साधु वर्तते। अपि च अस्मिन् मन्त्रे आगमत् इति क्रियापदं प्रयुक्तं वर्तते। अत्र आगमत् इति शब्दस्य अर्थः आगच्छतु इति। ननु भवतां मनसि एषा जिज्ञासा अवश्यं स्यात् यत् गम धातोः लोट लकारे आगच्छतु इति रूपं भवति, आगमत् इति कथम्? अर्थात आंग उपसर्गकात् गम धातोः ति कृते तत्र तिवादेशे आगम ति इत्यवस्थायां कर्तृशप् इत्यनेन शपि कृते आगम अ ति इत्यवस्थायां इषुगमीयमां छ इत्यनेन छादेशे तुगागमादिकार्ये आगच्छति इत्यवस्थायाम् एरुः इत्यनेन इकारस्य स्थाने उकारादेशे आगच्छतु इति रूपं भवति। किन्तु वेदे दृष्टानुविधिः भवति, छन्दसि दृष्टानुविधिः इति वचनं भवद्भिः श्रुतं स्यात्। तदनुसारं लोके तु आगच्छतु इति रूपं भवति, किन्तु वेदे छान्दसत्वात् अत्र मकारस्य स्थाने इषुगमीयमान् छ इत्यनेन छकारादेशो न जातः। अपि च ति इत्यस्य स्थाने यः उकारादेशः जातः तस्य वेदे छान्दसत्वात् लोपः संजातः।
अतः आगच्छतु इत्यस्य स्थाने वेदे आगमत् इति रूपं जातम्। अर्थात अत्र एवं भवद्भिः बोध्यं यत् लोटि छत्वाभावः उकार लोपश्च छान्दसः वर्तते इति। अतः इदं लोट लकारस्य रूपं बोध्यम्। अतः परं षष्ठो मंत्रः वर्तते यदंगदाशुषे त्वमग्ने भद्रं करिष्यसि तवेत्तत् सत्यमंगिरः। अर्थात हे अग्ने त्वं दाशुषे हविर्दत्वते यजमानाय यत्किमपि कल्याणं करिष्यसि करोषि वा तत्सकलमपि कल्याणं वस्तुतः तवैव अग्नेः एव कल्याणम् अस्ति इति भावः अस्मिन् मन्त्रे प्रकाशितो वर्तते। पूर्ववत् अस्मिन् मन्त्रेपि गायत्री छन्दः प्रयुक्तम् अस्ति। अस्य देवता अग्निः ऋषिश्च मधुच्छन्दा वैश्वामित्रः वर्तते। इदानीम् अस्य मन्त्रस्य भवन्तः अन्वयं पश्यन्तु। अंग अग्ने त्वं दाशुषे यद्भद्रं करिष्यसि तव इत तत् अंगिरः सत्यम् इति। एतत् मन्त्रे यानि पदानि सन्ति तेषाम् अर्थं पश्यन्तु। अंग इति निपातः वर्तते। अस्य अर्थः संबोधनं स्वाभिमुखीकरणम् इति। अर्थात हे अग्ने। अग्ने संबोधनान्तं पदम् अग्निनामक देव अर्थात अंग अग्ने अर्थात हे अग्निनामक देव त्वं दाशुषे अर्थात हविर्दत्तवते देवाय हविः समर्पितवते यजमानाय तत्प्रीत्यर्थं यद्भद्रं वित्त गृह पशुप्रजादि रूपं कल्याणं करिष्यसि अर्थात विधास्यसि तत् अर्थात यजमानाय कृतं धनादि रूप कल्याणं तव अर्थात भवतः अग्नेः इत अर्थात एव सुख हेतुः। हे अंगिरः अंगिरः इत्यपि संबोधनान्तं पदम्। हे अंगिरः अर्थात हे अग्ने सत्यम् अर्थात इदं सत्यं वर्तते न त्विह विसंवादो विद्यते कश्चित्। यतो हि यजमानस्य वित्तादि संपत्तौ सत्यां यज्ञाद्यनुष्ठानेन अग्नेरेव सुखं भविष्यति भवति वा। अर्थात यजमानस्य पार्श्वे यदा धनानि भविष्यन्ति तदा यजमानः तैः धनैः यज्ञं करिष्यति। तेन यज्ञेन तव अग्नेः एव सुखं संपत्स्यते इति भावः। तदनु अस्य मन्त्रस्य अर्थं पश्यन्तु। इदं तु ज्ञातं यत् मन्त्रे अस्मिन् अग्निं संबोधयन् अर्थात अग्निं स्वाभिमुखीकुर्वन् भक्तः यजमानः यज्ञानुष्ठाता आह हे अग्ने दाशुषे यजमानाय तत्प्रीत्यर्थं त्वं यत् भद्रं करिष्यसि यत्किमपि कल्याणं करोषि वा तत् तवैव भद्रम्। अर्थात यजमानस्य गृहादि रूपे भद्रे सति तद्द्वारा यज्ञाद्यनुष्ठानेन अग्नेः तवैव सुखं संपत्स्यते इत्यभिप्रायः। अस्मिन् मन्त्रे कानिचन पदानि समागतानि तेषां विशिष्टम् अर्थं पश्यन्तु। विशिष्टम् अर्थम् इत्युक्ते व्युत्पत्त्यादि लभ्यम् अर्थं पश्यन्तु। भद्रं भदि कल्याणे सुखे चेति धातुः तस्मात् धातोः रन् प्रत्यये सति भद्र इति शब्दः निष्पद्यते। अतः भद्र शब्दस्य अर्थः कल्याणं शिवं सुखादिकं वा मङ्गलं वा भवति। अत्र भद्र शब्दस्य अर्थः वित्तादिकम् इति। उक्तञ्च यद्वै पुरुषस्य वित्तं तद्भद्रं गृहा भद्रं प्रजा भद्रं पशवो भद्रमिति। अतः अत्र भद्र शब्देन सुख साधन हेतुभूत वित्तादिकं विवक्षितम्। दाशुषे इति पदं समागतम्। तत्र दाश्वान् साहुवान् मिड्वांश्च इति सूत्रेण
दासृधातुकः क्वसु प्रत्यांत एष शब्दो निपातितः। अर्थात दाश्वान् इति प्रथमैकवचने रूपं भवति, तत्र दासृ धातुः वर्तते, दानार्थकः कसु प्रत्ययश्च वर्तते। तस्यैव दाश्वान् इति यत् रूपं प्रथमैकवचने भवति तस्यैव चतुर्थैकवचने दाशुषे इति रूपं भवति। अर्थात दत्तवते। अंगिरः अंगिरा अंगारा इति वचनात् ये अंगारा आसंस्ते अंगिरसो भवन इत्यादि वचनात् अंगिरो नामक मूनि कारणत्वात् अंगार रूपस्य अग्नेः अंगिरस्त्वं बोध्यम्। अर्थात अग्निः अंगिराः इति कथ्यते इति बोध्यम्। अतः परं सप्तमो मंत्रः अस्य अग्निसूक्तस्य वर्तते। उपत्वाग्ने दिवे दिवे दोषावस्तर्धिया वयं नमो भरन्त एमसि। अस्मिन् मन्त्रे इदं वर्णितम् अस्ति यत् हे अग्ने प्रतिदिनं रात्रौ दिवसे वा वयं नमः कुर्वन्तः त्वाम् एव प्राप्नुमः, त्वामेव आगच्छामः, तव समीपे समागच्छामः इति। अस्यापि मन्त्रस्य ऋषिः मधुच्छन्दा वैश्वामित्रः वर्तते। देवता अग्निः छन्दश्च गायत्री नामकम् इति पूर्वम् उक्तमेव। अस्य मन्त्रस्य अन्वयं पश्यन्तु भवन्तः। अग्ने वयं दिवे दिवे दोषावस्तः धिया नमः भरन्तः उपत्वा एमसि। एमसि इत्यत्रापि आ इमसि इति विच्छेदः बोध्यः। अस्य मन्त्रस्य पदानाम् अर्थं पश्यन्तु। अग्ने अर्थात हे अग्नि नामक देव, इदमपि पदं संबोधनान्तम् अस्ति। वयम् अनुष्ठातारः, यज्ञकर्तारः। दिवे दिवे अर्थात प्रतिदिनं, प्रत्यहं वा। दोषावस्तः रात्रौ अहनि च। दोषावस्तः इत्यस्य अर्थः अन्यः अपि वर्तते। दोषा नाम रात्रिः, तस्याः आच्छादयिता आच्छादकः अर्थात तिमिरेपि स्वतेजसा प्रकाशकः दोषावस्तः इति। अस्तु, धिया अर्थात बुद्ध्या, नमः अर्थात नमस्कारं, नमनं, प्रणतिं, भरन्तः। भरन्तः अस्य तात्पर्यं सम्पादयन्तः, कुर्वन्तः, विदधतः। उप अर्थात समीपे। त्वा अर्थात त्वाम् अग्निम्। एमसि अर्थात आगच्छामः, प्राप्नुमः इति। एमसि इत्यत्र आ इति उपसर्गः वर्तते। इण् गतौ इति धातुः वर्तते। लट् लकार उत्तम पुरुष बहुवचनस्य च रूपमिदं बोध्यम्। तदनु अस्य मन्त्रस्य अर्थः भवति हे अग्ने अर्थात हे अग्नि नामक देवते, वयम् अनुष्ठातारः, यज्ञकर्तारः, प्रतिदिनं रात्रौ दिवसे च धिया बुद्ध्या हृदयेन तुभ्यं नमस्कारं समर्पयन्तः, तुभ्यं नमस्कारं निवेदयन्तः, तव समीपे आगच्छामः अर्थात त्वां प्राप्नुमः इति। अथवा दोषावस्तः इत्यस्य अर्थः रात्रावपि अंधकारेपि स्वतेजसा प्रकाशकः यः अग्निः तादृशं त्वाम् अग्निं वयं यज्ञकर्तारः यज्ञादि साधनेन यज्ञादि माध्यमेन प्राप्नुमः इति। अस्मिन् मन्त्रे एमसि इति पदं प्रयुक्तम् अस्ति। भवतां मनसि एषा जिज्ञासा अवश्यं स्यात् यत् एमसि इति रूपं कुत्रत्यम्। तर्हि श्रूयताम्। आ उपसर्गः इण् गतौ इति धातुः, ततः बहुवचने लट् लकार उत्तम पुरुष बहुवचने मस् प्रत्ययः भवति। आ इ मस्। अस्याम् अवस्थायाम् इदन्तो मसि इति एकं सूत्रम् अस्ति। तेन सूत्रेण
मस् इत्यस्य स्थाने इकारान्तत्वं विधीयते, अर्थात मस् इत्यस्य स्थाने मसि इति क्रियते। तेन आ इमसि ततः संधौ कृते एमसि इति रूपं भवति। इदं रूपं वैदिकं, यतोहि इदन्तो मसि इति सूत्रेण वेदे एव इकारान्तादेशः जायते, लोके तु एमः इति रूपं भवति। अतः परम् अष्टमो मंत्रः वर्तते राजन्तमध्वराणां गोपामृतस्य दीदिवीं वर्धमानं स्वे दमे इति। अर्थात पूर्वस्मिन् मंत्रे उक्तं यत् त्वाम् अग्निम् आगच्छामः उपैमः इति। तत्र जिज्ञासा भवति कीदृशम् अग्निं वयम् उपैमः, कीदृशम् अग्निं वयम् आगच्छामः प्राप्नुमः इति। तर्हि तस्यैव अग्नेः विशेषणवाचकानि पदानि अस्मिन् मन्त्रे प्रयुक्तानि विद्यन्ते। अस्मिन् मन्त्रेऽपि पूर्ववत् छन्दः, ऋषिः, देवता एतत्त्रयं बोध्यम्। किञ्च अस्मिन् मन्त्रे कीदृशम् अग्निं प्राप्नुमः इत्यस्य वर्णनं कृतं वर्तते। तत्र तावत् अन्वयं पश्यन्तु भवन्तः। हे अग्ने, अस्मिन् मन्त्रे अयं शब्दः नास्ति, तथापि अध्याहारः कर्तव्यः। हे अग्ने, राजन्तम् अध्वराणां गोपां ऋतस्य दीदिवीं स्वे दमे वर्धमानं त्वामुपैमसि इति। तदनुसारम् अस्य मन्त्रस्य पदानाम् अर्थान् पश्यन्तु। हे अग्ने, त्वाम् उपैमसि अर्थात त्वां प्राप्नुमः, त्वाम् आगच्छामः। कीदृशम् अग्निं प्राप्नुमः? राजन्तम्। राजन्तम् इत्यस्य अर्थः दीप्यमानं, यतोहि राज्रि दीप्तौ इति धातुः वर्तते, भवद्भिः श्रुतं स्यात्। अतः दीप्यमानं, प्रकाशमानम्। अपि च कीदृशम् अग्निं प्राप्नुमः? अध्वराणाम् अर्थात राक्षसादिकृत हिंसारहितानां यज्ञानां गोपाम् अर्थात रक्षकं, रक्षयितारं त्वाम् अग्निं प्राप्नुमः, आगच्छामः। ननु पुनः कीदृशम् अग्निं चेत् उच्यते ऋतस्य अर्थात सत्यस्य, अवश्यं भाविनः कर्मफलस्य, दीदिवीं। दीदिवीं इत्यस्य अर्थः पौनः पुण्येन भृशं वा द्योतकं, प्रकाशकम्, अभिव्यञ्जकम् अग्निं वयं प्राप्नुमः। आहुत्याधारम् अग्निं दृष्ट्वा शास्त्रप्रसिद्धं कर्मफलं स्मर्यते इति ज्ञायते एव। अस्तु, स्वे दमे वर्धमानं। स्वे अर्थात स्वकीये, निजे। दमे अर्थात गृहे, सदने, यज्ञशालायां वा। वर्धमानं समेधमानं, हविभिः उत्तरोत्तरं समेधमानं वृद्धियुक्तं भवन्तं अग्निं वयम् उपैमसि, प्राप्नुमः, आगच्छामः इति। इत्थम् अस्मिन् मन्त्रे त्वा उप एमसि इत्यस्य सप्तमे मन्त्रे उक्तस्य अंशस्य अनुवर्तनं भवति इति ज्ञातमेव। अतः अर्थः सम्पद्यते हे अग्ने त्वा उप एमसि, त्वाम् आगच्छामः। कीदृशम् अग्निम् उपैमसि अर्थात कीदृशम् अग्निं वयं प्राप्नुमः, वयम् आगच्छामः इति जिज्ञासायामेव मन्त्रः अयं समायातः। इत्थम् अस्य मन्त्रस्य अर्थः भवति, अर्थात हे अग्ने त्वा उप एमसि इति सप्तमे मन्त्रे उक्तम्। तत्र कीदृशम् अग्निम् उपैमसि अर्थात कीदृशम् अग्निं वयं प्राप्नुमः, आगच्छामः वा इति जिज्ञासायाम् अयं मन्त्रः समायातः। तदनुसारम् अस्य मन्त्रस्य अर्थः सम्पद्यते यत् देदीप्यमानं, प्रकाशमानं, अलौकिककान्तियुक्तं, राक्षसादिविहित हिंसा शून्य यज्ञानां रक्षकं, पालकं, अवश्यं भावी कर्मफल रूप सत्यस्य द्योतकं,
प्रकाशकम अभिव्यंजकम यज्ञशालादि रूप स्वकीय सदने हविभिः हविरादिभिः वर्धमानं समेधमानं ज्वाज्वल्यमानं त्वाम अग्निम अग्निनामकं देवं वयं यज्ञकर्तारः आगच्छामः प्राप्नुमः इति। अस्य सूक्तस्य नवमः अन्तिमश्च मन्त्रः वर्तते सनः पितेव सूनवेग्ने सूपायनो भव स च स्वानः स्वस्तये। अर्थात अस्मिन् मन्त्रे एषा कामना कृता वर्तते यत् अग्ने अस्माकं कृते सूपायनो भव, अस्माकं कृते स्वस्तये अस्मभ्यं स्वस्तये सचस्व च इति। अर्थात अस्माकं कल्याणाय समवेतो भव इति। पूर्ववत् अस्मिन् मन्त्रेपि छन्द आदिकं बोध्यम्। अस्य मन्त्रस्य अन्वयं भवन्तः पश्यन्तु। अग्ने सूनवे पिता इव नः सूपायनः भव नः स्वस्तये सचस्व। एतेषां पदानाम् अर्थान् पश्यन्तु। अग्ने संबोधनान्तं स्पष्टमेव, अर्थात हे अग्निनामक देव। सूनवे अर्थात पुत्राय, पिता अर्थात जनकः, इव अर्थात तत्सदृशः, अर्थात सूनवे पिता इव। नः अर्थात अस्माकं कृते, सूपायनः शोभन प्राप्ति युक्तः, भव अर्थात एधि। नः अस्माकं कृते अस्मभ्यं वा स्वस्तये विनाशराहित्याय सर्वविध कल्याणाय वा सचस्व अर्थात समवेतो भव। अर्थात अस्य मंत्रस्य अर्थः संपद्यते यत् हे अग्ने यथा पिता पुत्राय सुप्रापः अर्थात सदा सुलभः भवति, यदैव पुत्रः पितरं वाञ्छति तदैव तत्पुरतः पिता उपस्थितः भवति। एवमेव पुत्रस्य कल्याणाय अभ्युदयाय वा पिता यथा समर्पितो भवति, दत्तसर्वस्वः भवति, दत्तचित्तो भवति, तथैव त्वं हे अग्ने अस्माकं कृते सदा सुपायनः अर्थात सदा सुलभो भव, सदा सुप्रापः भव। अपि च अस्माकं समुत्कर्षाय, अस्माकं सुखसाधनाय, अस्माकं अभ्युदयाय, अस्माकं सर्वविध कल्याणाय वा समवेतो भव, समुपस्थितो भव इति। ऋग्वेदे मंत्रसंख्यादिकं किम् अस्ति इति भवद्भिः ज्ञातं। मंत्रसंख्या विषये ऋचां 10 सहस्राणि, ऋचां 500 च, ऋचामशीतिः पादश्च पारणं संप्रकीर्तितम् इत्यादिना सर्वम् उक्तं। का संख्या ऋग्वेदीय मंत्राणाम् इत्यपि उक्तम्। अस्मिन् पाठे तत्र ऋग्वेदस्य प्रथमस्य अग्निनामकस्य सूक्तस्य चतुर्थमन्त्रतः नवममन्त्रं यावत् षड्मन्त्राः भवद्भिः पठिताः। तत्र अग्निना परिवृतः पालितो वा यज्ञो देवेषु याति अर्थात देवेषु गच्छति इति तुरीये मंत्रे वर्णितम्। अग्निः देवैः सह यज्ञे आयातु इति पंचमे मंत्रे प्रार्थितम्। दाशुषे यजमानाय कृतं भद्रं वस्तुतः अग्नेः तवैव भद्रम् अस्ति इति षष्ठे मंत्रे प्रतिपादितम्। प्रतिदिनं नमनं कुर्वन्तो वयं त्वाम् अग्निम् आगच्छामः इति सप्तमे मंत्रे निगदितम्। कीदृशम् अग्निं वयं प्राप्नुमः आगच्छामो वा इत्यष्टमे मंत्रे वर्णितम्। पुत्राय पितेव अग्निः अस्माकं कृते सुलभः सर्वविधहितसाधकश्च भवतु इति नवमे मंत्रे कथितम्। तदेतत् सर्वं सम्यक् ज्ञातं भवद्भिः इति मन्ये। इदं सूक्तम् अत्रैव पूर्णं जातम्। अवशिष्टा अथर्वेदीयाः 4 मन्त्राः
तृतीयपाठे भवद्भिः पठिष्यन्ते। अत्र एतावदेव उक्त्वा अस्माभिः विरम्यते। धन्यवादः।